श्रीचन्द्र अष्टोत्तरशतनामावळि ॐ श्रीमते नमः ॐ शशिधराय नमः ॐ चन्द्राय नमः ॐ ताराधीशाय नमः ॐ निशाकराय नमः ॐ सुधानिधये नमः ॐ सुराराध्याय नमः ॐ ॐ सत्पतये नमः ॐ साधुपूजिताय नमः ॐ जितेन्द्रियाय नमः ॐ जयोद्योनये नमः ॐ ज्योतिश्चक्रप्रवर्तनाय नमः ॐ विकर्तनानुजाय नमः ॐ वीराय नमः ॐ विश्वेशाय नमः ॐ विदुषां पतये नमः ॐ दोषकराय नमः ॐ दुष्टदूराय नमः ॐ पुष्टिमते नमः ॐ शिष्टपालकाय नमः ॐ अष्टमूर्तिप्रियाय नमः ॐ अनन्ताय नमः ॐ कष्टदारुकुठारकाय नमः ॐ स्वप्रकाशाय नमः ॐ प्रकाशात्मने नमः ॐ द्युचराय नमः ॐ देवभोजनाय नमः ॐ कलाधराय नमः ॐ कालहेतवे नमः ॐ कामकृते नमः ॐ कामदायकाय नमः ॐ मृत्युसंहारकाय नमः ॐ अमर्त्याय नमः ॐ नित्यानुष्ठानुदाय नमः ॐ कृपाकराय नमः ॐ क्षीणपापाय नमः ॐ क्षयवृद्धिसमन्विताय नमः ॐ जैवातृकाय नमः ॐ शुचये नमः ॐ शुभ्राय नमः ॐ जयिने नमः ॐ जयफलप्रदाय नमः ॐ सुधामयाय नमः ॐ सुरस्वामिने नमः ॐ भक्तानामिष्टदायकाय नमः ॐ भुक्तिदाय नमः ॐ मुक्तिदाय नमः ॐ भद्राय नमः ॐ भक्तदारिद्र्यभञ्जकाय नमः ॐ सामगानप्रियाय नमः ॐ सर्वरक्षकाय नमः ॐ सागरोद्भवाय नमः ॐ भयान्तकृते नमः ॐ भक्तिगम्याय नमः ॐ भवबन्धविमोचकाय नमः ॐ जगत्प्रकाशकिरणाय नमः ॐ जगदानन्दकारणाय नमः ॐ निस्सपत्नाय नमः ॐ निराहाराय नमः ॐ निर्विकाराय नमः ॐ निरामयाय नमः ॐ चादिताय नमः ॐ भव्याय नमः ॐ भुवनप्रतिपालकाय नमः ॐ सकलार्तिहराय नमः ॐ सौम्यजनकाय नमः ॐ साधुवन्दिताय नमः ॐ सर्वागमज्ञाय नमः ॐ सर्वज्ञाय नमः ॐ सनकादिमुनिस्तुत्याय नमः ॐ शितच्चत्रध्वजोपेताय नमः ॐ सीताङ्गाय नमः ॐ सीताभूषणाय नमः ॐ श्वेतमाल्याम्बरधराय नमः ॐ श्वेतगन्धानुलेपनाय नमः ॐ दशाश्वरथसंरूढाय नमः ॐ दण्डपाणये नमः ॐ धनुर्धराय नमः ॐ कुन्दपुष्पोज्वलाकाराय नमः ॐ नयनाब्जसमुद्भवाय नमः ॐ आत्रेयगोत्रजाय नमः ॐ अत्यन्तविनयाय नमः ॐ प्रियदायकाय नमः ॐ करुणारससम्पूर्णाय नमः ॐ कर्कटप्रभुवे नमः ॐ अव्ययाय नमः ॐ चतुरश्रासनरूढाय नमः ॐ चतुराय नमः ॐ दिव्यवाहनाय नमः ॐ विवस्मन्मण्डलाग्नेय वासे नमः ॐ वसुसमृद्धिदाय नमः ॐ महेश्वरप्रियाय नमः ॐ दान्ताय नमः ॐ मेरुगोत्रप्रदक्षिणाय नमः ॐ ग्रहमण्डलमध्यस्थाय नमः ॐ ग्रसितार्काय नमः ॐ ग्रहाधिपाय नमः ॐ द्विजराजाय नमः ॐ द्युतिलकाय नमः ॐ द्विभुजाय नमः ॐ द्विजपूजिताय नमः ॐ औदुम्बरनगावासाय नमः ॐ उदाराय नमः ॐ रोहिणीपतये नमः ॐ नित्योदयाय नमः ॐ मुनिस्तुत्याय नमः ॐ नित्यानन्दफलप्रदाय नमः ॐ सकलाह्लादकराय नमः ॐ पलाशससमिधप्रियाय नमः इति श्रीचन्द्राष्टोत्तरशतनामावली सम्पूर्णम्